तदात्मानं सृजाम्यहम्। प्राणाय साधुना विनाशाय महच्च तद्भारतं महाभारतं। महाभार उपपदात् तन् धातुः डप् प्रत्यये महाभारतपदं निष्पद्यते। भगवान् कृष्णद्वैपायनः वेदव्यासः महाभारतं विरचितवान्। अत्र प्रमुखं छन्दः अनुष्टुप्, गुणः प्रशान्तः, भारतीवृत्तिः विद्यते। अत्र प्रमुखरसः शान्तरसः भवति। वेदे प्रतिपादितानि सर्वाणि तत्त्वानि अस्मिन् सन्ति इति कृत्वा एतत् पञ्चमो वेदः इति उच्यते। अस्य महाभारतस्य भागत्रयं वर्तते, जय, भारत, महाभारतम् इति। यदा इदं जय आसीत् तदानीम् अत्र 8800 श्लोकाः आसन्। यदा भारतम् आसीत् तदा 24,000 श्लोकाः आसन्। यदा महाभारतम् अभूत् तदानीं लक्षात्मकश्लोकाः प्राभवन्। महाभारते 18 पर्वाणि। तेषु प्रथमपर्वस्य नाम भवति आदिपर्व। अन्त्यपर्वणः नाम स्वर्गारोहणपर्व। एतेषु पर्वसु सर्वबृहत्तमपर्वणः नाम शान्तिपर्व, सर्वलघुतमपर्वणः नाम महाप्रस्थानिकपर्वः। महाभारतस्य आदिपर्वणि शकुन्तलपक्षानाम् अस्ति। वनपर्वणि तु मत्स्य, नल, रामपक्षानि सन्ति। अनुशासनपर्वणि विष्णुसहस्रनाम अस्ति, किन्तु भीष्मपर्वणि तु श्रीमद्भगवद्गीता अस्ति। महाभारतस्य प्रथमश्लोकः वर्तते, नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। क्रमानुसारं महाभारतस्य 18 पर्वाणि भवन्ति। आदिपर्व, सभापर्व, वनपर्व, विराटपर्व, उद्योगपर्व, भीष्मपर्व, द्रोणपर्व, कर्णपर्व, शल्यपर्व, सौप्तिकपर्व, स्त्रीपर्व, शान्तिपर्व, अनुशासनपर्व, आश्वमेधिकपर्व, आश्रमवासिकपर्व, मुसलपर्व, महाप्रास्थानिकपर्व, स्वर्गारोहणपर्व। सम्प्रति प्रत्येकस्मिन् पर्वणि ये विषयाः सन्ति इति आलोचयामः। आदिपर्व। अत्र हंसावतारः, हिडिम्बवधः, वगवधः, चैत्ररथस्वयंवरः, सर्पयज्ञः, विदुरागमनं, सुभद्राहरणं, खाण्डवदाहः वर्तते। सभापर्व। अत्र राजस्वीय आरम्भः, जरासन्धवधः, शिशुपालवधः इत्यादयः विषयाः वर्तन्ते। आरण्यपर्व। अत्र जटासुरवधः, यक्षयुद्धः, अर्जुनस्य वनगमनं, मार्कण्डेयविषयः, द्रौपदीहरणं, जयद्रथविमोक्षः, रामपक्षानम् इत्यादयः विषयाः वर्तन्ते। विराटपर्व। पाण्डवप्रवेशः, अज्ञातवासः, समयपावनं, कीचकवधः इत्यादयः विषयाः अस्मिन् पर्वणि वर्तते। उद्योगपर्व। अत्र अम्बापक्षानं पर्वाणि इत्यादयः वर्तन्ते। भीष्मपर्व। अत्र श्रीमद्भगवद्गीता वर्तते। अत्र अनन्तरं भवति द्रोणपर्व। अत्र द्रोणाभिषेकः, अभिमन्युवधः, जयद्रथवधः, घटोत्कचवधः, द्रोणवधः इत्यादयः विषयाः वर्तन्ते। कर्णपर्व। अत्र कर्णवधः वर्तते। शल्यपर्व। अत्र छन्दवेषः, शल्यवधः वर्तते। सौप्तिकपर्व। अत्र अस्मिन् पर्वणि पाण्डवानां वीराः शयनावस्थायाम् अश्वत्थाम्ना संहारविषयः उल्लिखितोऽस्ति।
स्त्रीपर्व। अत्र कुन्ती युधिष्ठिराय कर्णस्य जन्मवृत्तान्तमुक्त्वा तस्य कृते श्राद्धः आचरणीयः इति उक्तवती। परन्तु अत्र क्षुब्धः सन् युधिष्ठिरः स्त्रीजात्यै अभिशप्तवान्, इतः प्रभृति कापि स्त्री गोपनीयवृत्तान्तं मा स्थापयतु इति। अत्र गान्धारी कृष्णम् अभिशप्तवती, यतोहि तस्याः वंशः नष्टः जातः, तथैव कृष्णस्य यदुवंशोऽपि नष्टो भविष्यति। तदर्थमेव अस्य पर्वणः नाम स्त्रीपर्व इति। शान्तिपर्व। अत्र राजधर्मानुशासनं मोक्षधर्मपर्वणि वर्तन्ते। अनुशासनपर्व। अत्र भीष्मस्वर्गारोहणं भवति, प्रमुखं विषयं भवति। अश्वमेधिकपर्व। अत्र अश्वमेधयागः, अनुगीता, वैष्णवपर्वाणि इत्यादयः वर्तन्ते। आश्रमवासीपर्व। अत्र आश्रमवासः, नारदागमनपर्वाणि इत्यादयः वर्तन्ते। मौसलपर्व। अत्र बलरामश्रीकृष्णयोः स्वर्गयात्रा वर्णिता अस्ति। महाप्रास्थानिकपर्व। अत्र महाभारतस्य सर्वलघुपर्वस्ति महाप्रास्थानिकपर्व। स्वर्गारोहणपर्व। अत्र हरिवंशपर्व, विष्णुपर्व, भविष्यपर्व वर्तन्ते। यत्र युधिष्ठिरः अनुजानां नरकात् करुणाचित्कारं श्रुतवान्। अन्तिमे महाभारतस्य सारः उपवर्णितस्ति। सर्वान्तिमे ऊनविंशतिपर्व इति नामकरणं कृत्वा परिशिष्टभागत्वेन हरिवंशमहापुराणस्य योगः विहितोऽस्ति। अत्र 119 अध्यायाः सन्ति। कुरुवंशस्य अन्तिमराजा परीक्षितः सर्वान्तिमराजा निचक्षुः। महाभारतस्य अपरं नाम पञ्चमवेदः इत्युच्यते, यतोहि अत्र विष्णुसहस्रनाम, अनुगीता, भीष्मस्तवराज, गजेन्द्रमोक्षः, श्रीमद्भगवद्गीता वर्तते इति। अस्यापि अपरं नाम पञ्चमरत्नम् इति उच्यते। महाभारतस्य कथावस्तु। चन्द्रवंशस्य महाराजः प्रदीपस्य पुत्रः शान्तनुः देवीं गङ्गां विबोढवान्। विवाहकाले जातपुत्राणां विसर्जनं गङ्गायामेव भवतीति गङ्गायाः प्रतिज्ञा आसीत्। परन्तु यदा शान्तनुः नाङ्गीकरिष्यति तदानीम् अहं पुनरपि गङ्गां गमिष्यामि इति। तथैव सप्तपुत्राणां गङ्गायां विसर्जनम् अनन्तरम् अष्टमपुत्रस्य विसर्जनं समये शान्तनुः नाङ्गीकारः कृतवान् इति कृत्वा गङ्गा पुनरपि नदीं गतवती। तदनन्तरम् अयम् अष्टमपुत्रः भीष्मः पितुः शान्तनोः शोकम् अनुभूय सत्यवतीम् आनय पुनरपि विवाहितवान्। तस्याः सत्यवत्याः द्वौ पुत्रौ अजायतां चित्राङ्गदं विचित्रवीर्यं च इति। अयं भीष्मः तयोः द्वयोः पुत्रयोः कृते तिस्रः राजकन्याः आनयन्। तत्र आद्या अम्बा लज्जाम् अभिप्राप्य गतवती। सैव प्रतिज्ञां कृत्वा अन्तिमकाले भीष्मं हतवती। अम्बिकायाः धृतराष्ट्रः, अम्बालिकायाः पण्डुः, एकस्याः दास्याः पिदुरः इति त्रयः पुत्राः सम्भवन्। अयम् अग्रजः धृतराष्ट्रः अन्धत्वात् सिंहासनं नैव आरूढं। तत्स्थाने तु पण्डुः स्वीकृतवान्। तेषां त्रयाणामपि विवाहः जातः। धृतराष्ट्रस्य गान्धारी, पण्डोः कुन्ती इति। धृतराष्ट्रस्य शतपुत्राः जाताः। तेषु आद्यः दुर्योधनः, कन्या दुशीला इति। दुशीलायाः पतिः जयद्रथः। अयं च जयद्रथः अर्जुनेन हतः। कुन्तीगर्भात् त्रयः पुत्राः आसन्, युधिष्ठिरः, भीमः, अर्जुनादयः। पण्डोः द्वितीयायाः पत्न्याः गर्भात् द्वौ नकुलः सहदेवौ जातौ इति। एवं क्रमेण पञ्चपाण्डवाः शतकौरवाः सम्भवन्। मृगयया पण्डुः दिवं गतवान्। पुनश्च अन्धः धृतराष्ट्रः सिंहासनं लब्धवान्। दुर्योधनस्य मातुलः गान्धार्याः अनुजः शकुनिः एतयोः परिवारयोः कलहं संस्थापितवान्। अत्र द्यूतक्रीडायां पाण्डवाः पराजितवन्तः। अतः 14 वर्षाणि राज्यात् बहिः प्रावसन्। तत्र 12 वर्षानन्तरम् एकवर्षम् अज्ञातवासेन मत्स्यदेशस्य राजा विराट् सहायेन स्थितः पाण्डवाः। तत्रापि कीचकस्य अपव्यवहारं दृष्ट्वा गदाधारी भीमः तं हतवान्।
तत्र तेषां छद्मनामानि आसन्, यथा युधिष्ठिरस्य व्याघ्रपादः, भीमसेनस्य वल्लभः, अर्जुनस्य बृहन्नला, नकुलस्य ग्रन्थिकः, सहदेवस्य अरिष्टनेमि इति नामानि आसन्। पुनश्च द्रौपद्याः शैलेन्द्री आसीत्, अर्जुनस्य पत्नी सुभद्रा, तस्य पुत्रः अभिमन्युः, अभिमन्योः पत्नी उत्तरा, उत्तरायाः गर्भे अश्वत्थामा ब्रह्मास्त्रं प्रेषितवान्। कर्णस्य मातुः नाम राधा, पिता अधिरथः इति इयं तु पालिता माता, परन्तु जन्मदात्री कुन्ती, पिता सूर्यः इति। पितामहः भीष्मस्य घातकः शिखण्डी भवति। कर्ण अभिमन्युं घटोत्कचम् इन्द्रास्त्रेण हतवान्। द्रुपदराजं द्रोणाचार्यः हतवान्। कर्णः अभिमन्युं घटोत्कचं हतवान्, द्रुपदराजं द्रोणाचार्यः हतवान्, अतः द्रुपदपुत्रः धृष्टद्युम्नः द्रोणाचार्यं हतवान्। युधिष्ठिरः शल्यं हतवान्, सहदेवः शकुनिं हतवान्, बेलालसेनः भीमस्य पौत्रः आसीत्, भीमः सर्वान् शतकौरवान् हतवान्, दुर्योधनस्य च जानभङ्गं कृतवान्, अर्जुनः जयद्रथं कर्णं च हतवान्, अभिमन्युः लक्ष्मणं हतवान्, अश्वत्थामा धृष्टद्युम्नं हतवान्, भीष्मः उत्तरकुमारं स्वयं च हतवान्। कर्णस्य, द्रोणाचार्यस्य, भीष्मस्य च गुरुः परशुरामः आसीत्। एकलव्यस्य पिता हिरण्यधनुकः, शकुनेः पिता सुबलः, माता सुधर्मा, तस्य पत्नी आरसी, पुनश्च उलूकः इति। अर्जुनस्य एकः पुत्रः इरावान् आसीत्, तम् अलम्बुसः हतवान्। अश्वत्थामा, बाली, व्यासः, हनुमान् च, विभीषणः, कृपा, परशुरामश्च सप्तैति चिरञ्जीविनः। एते चिरञ्जीविनः भवन्ति। धन्यवादः।